श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं षट्चत्वारिंशः सर्गः। ततोद्यां पृथिवीं चैव वीक्षमानावनौकसः ददृशु सन्ततो सन्ततौ बाणैर्भ्रातरौ रामलक्ष्मणौ दृष्ट्वेवो परते देवे कृतकर्मणि राक्षसे आजगामाततं देशं ससुग्रीवो विभीषणः नीलश्च द्विविदो मैन्दः सुषेण कुमुदोऽङ्गदः तूर्णं हनुमता सार्धम् अन्वशोचन्त राघवो अचेष्टौ मन्दनिश्वासौ शोणितेन परिप्लुतौ शरजालचितौ स्तब्धौ शयानौ शरतल्पगौ निःश्वसन्तौ यथा सर्पौ निश्चेष्टौ दीनविक्रमौ रुधिरस्रावदिग्धाङ्गौ तपनीयाविवध्वजौ तौ वीरशयने वीरौ शयानौ मन्दचेष्टितौ यूतपै स्वैः प्रपरिवृत्तौ वाप्यव्याकुल लोचनैः राघवौ पतितौ दृष्ट्वा शरजालसमन्वितौ बभूवुर्व्यथिता सर्वे वानराः सविभीषणाः अन्तरिक्षं निरीक्षन्तौ दिशः सर्वाश्च वानराः न चैनं मायया छन्नं ददृशु रावणीं रणे तं तु माया प्रतिच्छन्नम् माय एव विभीषणः वीक्षमाणो ददर्शाग्रे भ्रातुः पुत्रमवस्थितम् प्रतिमकर्माणम् अप्रतिद्वन्द्वमाहवे ददर्शान्तर्हितं वीरं वरदानाद्विभीषणः तेजसा यशसा चैव विक्रमेण च संयुतः इन्द्रजित्तवतात्मनः कर्मतौ शयनौ समीक्ष्य च शयानौ समीक्ष्य च उवाच परमप्रीतो हर्षयन् सर्वराक्षसान् दूषणस्य च हन्तारौ करस्य च महाबलौ साधितौ मामकैर्बाणैर्भ्रातरौ रामलक्ष्मणौ नेमौ मोक्षयितुं शक्या एतस्माद्विषु बन्धनात् सर्वैरपि समागत्य सर्षिसङ्गैः सुरासुरैः यत्कृते चिन्तयानस्य शोकार्तस्य पितुर्मम अस्पृष्ट्वा शयनं गात्रैस्त्रिया मायाति शर्वरी कृत्स्नेयं यत्कृते लङ्का नदी वर्षा स्विवाकुला सोऽयं मूलहरो नर्तः सर्वेषां शमितो मया रामस्य लक्ष्मणस्यैव सर्वेषां च वनौकसां विक्रमा निष्फलाः सर्वे यथा शरदितो यदाहम् एवमुक्त्वा तु तान् सर्वान् राक्षसान् परिपश्यतः यूतपानपि तान् सर्वान् ताडयस्य च रावणिः नीलं नवभिराहत्य मैन्दं सद्विविधं तथा त्रिभिरमित्रघ्नस्तताप परमेशुभिः जाम्बवन्तं महेश्वासो विद्वाग्बाणेन वक्षसि हनुमतो वेगवतो विससर्ज शरां दश गवाक्षं शरभं चैव दावत्यमित विक्रमौ द्वाभ्यां महावेगो विव्याधयुधि रावणिः गोलाङ्गूलेश्वरं चैव वालिपुत्रमताङ्गतं विव्याधम बहुभिर्बाणैस्तव रमा
तवरमाणोत रावणि तान् वा नरव वरान् भित्वा शरैरग्निशिखोपमैः ननाद बलवांस्तत्र महासत्वः स रावणिः तानर्दयित्वा बाणैर्गस्त्रासयित्वा च वानरान् प्रजहास महाबाहुर्वचनं चेदमब्रवीत् शरबन्धेन घोरेण मया बद्धौ च मुमुखे सहितौ भ्रातरावेतौ निशामयत राक्षसाः एवमुक्तास्तु ते सर्वे राक्षसा कूटयोधिनः परं विस्मयमापन्नाः कर्मणा तेन हर्षिताः विनेदुश्च महानादान् सर्वे ते जलदोपमाः हतो राम इति ज्ञात्वा रावणीं समपूजयन् निष्पन्दौ तुस्तदा दृष्ट्वा भ्रातरौ रामलक्ष्मणौ वसुधायां निरुच्छ्वासौ हतावित्यन् वमन्त्यत हर्षेण तु समाविष्ट इन्द्रजित् समितिञ्जयः प्रविवेश पुरीं लङ्कां हर्षयन् सर्वनैरृतान् रामलक्ष्मणयो दृष्ट्वा शरीरे सायकैश्चिते सर्वाणि चाङ्गोपाङ्गानि सुग्रीवं भयमाविशत् समुवाच परित्रस्तं वानरेन्द्रं विभीषणः स्वाष्पवदनं सबाष्पवदनं दीनं क्रोधव्याकुललोचनम् अलं त्रासेन सुग्रीव बाष्पवेगो निगृह्यताम् एवं प्रायाणि युद्धानि विजयो नास्ति नैष्टिकः सभाग्यशेषतास्माकं यदि वीर भविष्यति मोहमेतौ प्रहास्येते महात्मानौ महाबलौ पर्यवस्थापयात्मानम् अनाथं मां च वानर सत्यधर्माभिरक्तानां नास्ति मृत्युकृतं भयम् एवमुक्त्वा ततस्तस्य जलक्लिन्नेन पाणिना सुग्रीवस्य शुभे नेत्रे भ्रममार्ज विभीषणः ततः सलिलमादाय विद्यया परिजप्य च सुग्रीवनेत्रे धर्मात्मा भ्रममार्ज विभीषणः विमृज्य वदनं तस्य कपिराजस्य धीमतः अब्रवीत् कालसम्प्राप्तं सम्भ्रान्तमिदं वचः न काल कपिराजेन्द्र वैक्लव्यम् अवलम्बितुम् अतिस्नेहोऽपि कालेऽस्मिन् मरणायोपकल्पते तस्मादु उत्सृज्य वैक्लव्यं सर्वकार्यविनाशनं हितं रामपुरोगाणां सैन्यानामनुचिन्तय अथवा रक्ष्यतां रामो यावत् संज्ञा विपर्ययः लब्धसंज्ञौ हि काकुत्स्थौ भयं नौ व्यपनेष्यतः नैतत् किञ्चन रामस्य न च रामोऽसु मूषति मुमूर्षति नैतत् किञ्चन रामस्य न च रामो मुमूर्षति न ह्येनं हास्यते लक्ष्मी दुर्लभाया गतायुषां तस्मादाश्वासयात्मानं बलं चाश्वासयत्स्वकं यावत् सैन्यानि सर्वाणि पुनः संस्थापयास्यहम् एते हि पुल्लनयनास्त्रासादागतसान्द्वसाः कर्णे प्रकथिता हरयो हरिसत्तम मां तु दृष्ट्वा प्रधावन्तम् अनीकं सम्प्रहर्षितं त्यजन्तु हरयस्त्रासं भक्तपूर्वामिव स्रजम् समाश्वास्य तु सुग्रीवं राक्षसेन्द्रो विभीषणः विद्रुतं वानरानीकं तत्समाश्वासयत् पुनः
इन्द्रजित्तुमामायः सर्वसैन्यसमावृतः विवेशनगरीं लङ्कां पितरं चाभ्युपागमम् पितरीं चाप्युपागमत् तत्र रावणमासाद्य अभिवाद्य कृताञ्जलिः आचचक्षे प्रियं पित्रे निहतौ रामलक्ष्मणौ उत्पपात ततो हृष्टः पुत्रं च परिषश्वजे रावणो रक्षसां मध्ये श्रुत्वा शत्रूनिपातितौ उपाग्राय च तं मूर्ध्नि पप्रच्छ प्रीतमानसः पृच्छते च यथा वृत्तं पित्रे तस्मै न्यवेदयत् यथा तौ शरबन्धेन निश्चेष्टौ निष्प्रभौ कृतौ सहर्ष वेगानु गतांतरात्मा श्रुत्वा गिरं तस्य महारथस्य जगौ स्वरं दाशरते समुत् प्रहृष्टवाचाभिनन्दपुत्रम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे षट्चत्वारिंशः सर्गः।